वैष्णवी चक्रभीनस्य रुधिरस्रावसम्भवै सहस्रशो जगद्व्याप्तं तत्प्रमाणे महासुरै शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वायवाहनत् पृथक् मातृकोपसमाविष्टौ रक्तबीजो महासुरं तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातैरुक्तुः धस्तेन सञ्चतसोऽसुरा तैश्चासुरासृक्सम्भूरैरसुरैः सकलं जगत् व्याप्तमासि ततो देवा भयमा जग्मुरुत्तमं तान् व्यसनान् सुरान् दृष्ट्वा चण्डिका प्रहसोत्तरा उवाच कालीं चामुण्डी विस्तीर्णं वदनं कुरु मत्स्यस्त्रपातसम्भूतान् रक्तबिन्दन महासुरं रक्तबिन्दः प्रतीच्छोदं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरम् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति। भक्ष्यमाणास्तु या चोग्रा नीचत् पश्यन्ति चापरि इति कृत्वा तं ततो देवी शूलेनाभिजगानदं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वजघानाथ गदया तदचण्डिकां न चास्या वेदनां चक्रे गदापातुल्पिकामपि तस्याः तस्य देहादु बहुशुस्रावशोणितं यदस्तस्तद्वक्रेण चामुण्डा सम्प्रतीशति मुखे समुद्गता यस्या रक्तपातन महासुरं ताश्च खदाथ चामुण्डा पपूतस्य च शोणितं देवी शूलेन वज्रेण बाणिरसिभिरुष्ठिभिः जघान रक्तबीजं तं चामुण्डापित शोणितं सपपातमहिपृष्ठे सहस्रसङ्घसमाहत निरतक्ष महिपाल रक्तबीजो महासुरो ततस्ते हर्षमतुल मवापुस्तिदशान्नव तेषां मातृगणजातो ननरता शृङ्गमौद्धता। ध्यानम् ॐ बन्धुकगञ्जननिभं रुचिराक्षमाणां पाशाङ्कुशौ च वरदां निजबाहुदण्डै बिभ्राणमिन्दुसकला भरणं त्रिनेत्र मरधाम्बिकी समनिशं वपुरास्तयामि। ॐ राजोवाचः विचित्रमिदमाख्यातं भगवन् भवता मम दिव्याचरित्रमाहात्म्यं रक्तबीजपधाश्रितं वैवस्वतमहं शक्तुं रक्तबीजै निपातिति चकार शम्भो यत्कर्म निःशुम्भस्यातिकोपनम्। ऋषिरुवाच चकारकोपमतुलं रक्तबीजै निपातिति शम्भासुरनिशम्भस्य हतस्वनसि चाहवे हन्यमानं महासैन्यं विलोक्यामर्षदूहन् अव्यधावनि सम्भोत मुख्ययासुरसेनया तस्याग्रतस्तथा पृष्टि पारसयस्य महासुरा छन्दष्टोष्टपुडा क्रुद्धा हन्दं देवीमुपाजजौ आजगाम महावीर्य शम्भोऽपि सोबलीव्रत निहन्दं चण्डिकां कोपा ऋतुवाजुद्धं कमात्रभि ततुजुद्धमतीवासि देवीया शम्भो निशम्मयो शरवर्षमतीवोग्रं मेघयरिव वर्षतं चेच्छदास्तास्रङ्गभ्यं चण्डिकासु सुरगतरै ताडयामास जङ्गीषु शस्त्रघैरीश्वरीश्वर निशुम्भं निषिदं खड्गं चर्म चदाय सुप्रभम् अतायणमूर्धिं सिंहं देवीया वाहनमुत्तमं तडिते वाहने देवी शिरोप्रीणासिमुत्तमं निशुम्भस्यासु चिच्छेद चर्म चाप्यष्टचन्द्रकम् छिन्नचर्मणि खड्गे च शक्तिं चिक्षपसोऽसुर तामपश्यति धाचक्री चक्रिणाभिमुखागतं कोपाद्मातुनिशुम्भोत शूलं जग्राहदानवः आयन्दं मुष्टिपादीनं दिवि तच्चाप्यचूर्णयन् आविध्वदगदं सोऽपि। चिक्षेप चण्डिकां प्रति सापि दिव्या त्रिशूलेन भिन्ना भस्मतमागता तत परशुहस्तं तमायन्दं दद्यपुङ्गवम् आह्यत्य देवी बाणौ घैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भादर्दिवसङ्क्रुद्ध प्रजौहन्दो ममाम्बिकाम्। सरथस्तथातिउचै गृहीता परमायुधि भुजैरष्टभिरतूलै व्याप्यसे संबभूनवं तमायन्दं समालोक्य देवी शङ्खमवादय जासद्धं च विधनुष्य करातीव दुसहं पुरयामास ककु निजघण्टासुनेन च समस्तदैत्यसंज्ञानं तेजबद्धो विधायिना तत सिंहमहानादि स्त्यादितेव महामदे पुरयामास गगनं गां तथैव दिशो दश ततः काली समतपति गगनं क्षम्यताडयत् खराभ्यं तनिनादेन प्राक्स्त्वनस्ते तिरोहिता अट्टट्टः समशिवं शिवदेवती चकारः तैः शब्दैरसुरास्त्रीषु शुम्भकोपं वरं यजौ दुरात्मं तिष्ठ तिष्ठेति व्याजहारं विगाददा तदा जैत्यभीतं देवीरकाशसंस्थिति शुम्भिना व्यक्तदाशक्ति मुक्त्वदलादिभीषणा आयन्दिवन्निकुटाभा सा निरस्तमहोलकया सिंहनादेन संभस्य व्याप्तं लोकत्रयान्तरं निर्घातनिशुन घोर जितवानवनीपते शम्भमुखतं क्षरं देवी शम्भस्तं प्रयिताक्षरं चिच्छेद ससुरैरुग्री शतशोथ सहस्रश ततसा चण्डिका क्रुद्धा शूलेनाभिजघानतं सदधाभियुतो भूमौ मूर्छितो निपपातः। ततो निसंभवे सम्प्राव्य चेतनामातकार्मुक आजघान शरीर्देवीं कालीं च शरणं तथा पुनश्च कृत्वा बाहूना मयुतं धनुजेश्वर चक्रायुधेन दितिज छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छद तानि चक्राणि सस्रे सायं कश्चदान् ततो निसंभवेगेन गदामादाय चण्डिकाम् अभियधावदवैहन्दं दत्यसेना समावृत तस्यापतदेवासु गदां चिच्छद चण्डिका खड्गेन सितधारेण स च शूलं समादधिं शूलहस्तं समायन्दं निसंभवमरार्दनं हृदिबिभ्यादशूलेन वेगाविद्धेन चण्डिका भीनस्य तस्य शूलेन हृदयानि स्फुतोपर महाबलो महावीर्यै तिष्ठति पुरुषो वदं तस्य निष्क्रामतो देवी प्रहस्य सुनवत्तद शिरसि खड्गेन ततो सा पदध्रुवि ततो सिंहदखादग्रो दष्टाक्षिणो शिरोधराम् असुरास्तं तथा काली शिवदेवति तथा परान् कौमारी शक्तिर्भिर्ना केचिन्नेषु महासुरा ब्रह्मणि मन्त्रोपतेन त्वेनान्य निराकृताः माहेश्वरीति शूलेन भिन्ना पितुस्तथा परि वाराहि तुण्डघातेन केचिचुन्निवृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यदानवः कृता वज्रेण चन्द्रहस्ताग्र विमुक्तेन तथा परिं केचिद्दिनेसुरसुरा केचिनष्टमहाहवा भक्षिताश्च परे काली शिवद्युति मृगाधिपै। ॐ ध्यानम्। हेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुसरयुताङ्कुश पाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरि हृदि भजामि धृतेन्दुलेखा। ॐ ऋषिरुवाच निशुम्भं नियतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं जैव शुम्भक्रुद्धिव्रवीव च बलाबलीपादृष्टि त्वं मा दुर्गे गर्भमावह अन्यासं बलमाश्रित्य युध्यसे जातिमानिनी। देवी उवाच। एकेवाहं जगत्रय्यो द्वितीया काममापरा पश्येता दुष्टमज्जीव विसन्त्योमतिभूतय ततः समस्ताथा दिव्यो ब्रह्माणि प्रमुखालयं तस्या दिव्यास्तनौ जग्मु रेकेवासी तदाम्बिका। देवी उवाच अहं विभूत्याः बौर्विरीहरूपेर्जदा स्थिता तत्सहुकं मयि केव तिष्ठाम्यजो स्थिरो भवः। ऋषिरुवाच ततः प्रपवृते युद्धं दिव्यशुम्भस्य चोभय पश्यतां सर्वदेवानामसुराणां च दारुणं सर्वशैषितैस्तस्त्रैस्तथा शैश्चैव दारुणीं तयोर्युद्धमभूद्वयो सर्वलोकभयङ्करम्। दिव्यान्नस्त्राणि सदसो मुमुचेदान्यथम्बिका बभञ्चदानि दैत्येन्द्र शतपतिघातकरतभिः मुक्तानि तन चास्त्राणि दिव्यानि परमेश्वरी बभञ्चलिवोग्रु हुङ्कारो चरणादिभिः तथा सरसदैर्देवी माच्छादयत सोऽसुर सापि तत्कुपिता देवी धनुष्यच्छदते स्वि छिन्नधनुषि दैत्येन्द्र तथा शक्तिमथा दधि चिच्छेदविचक्रेण तामपश्य करीस्थितां तदा खड्गमपादाय शतचण्डं च भानव अभियधावत तदा देवीं दतीयानामाधिपीश्वर तस्यापतदेवासु खड्गं चिच्छद चण्डिका धनुर्मुग्धैषितेर्वाणी शर्मचर्ककरामलं हतास्वसदतादतीय छिन्नधन्नभिसारथि जग्रहमुद्गरं घोर अम्बिका निधनोद्यद चिच्छदापतत तस्य मुद्गरं निशितैशरै तथापि स्वभ्यधावतं मुष्टिमध्यं विवेकवान् समुष्टिं पातयमास हृदये दत्यपुङ्गव दिव्यास्तं चापि सा देवी तलेन रस्य तार्यं तलप्रहाराभियुतो निपपातमहीतले स दैत्यराज सहसा पुनरेव तथोत्थित उत्पत्य च प्रैगृच देवीं गगनमास्थित तत्रापि सा निराधारा जुजुद्धे तन चण्डिका। निजुद्धखेदतादतीयो चण्डिका च परस्परं चक्रतु प्रथमं सिद्ध्य मुनिविस्मयकारकं ततो निजुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षिप धरणीतले स क्षिप्तो धरणीं प्राप्य मुष्टिमध्यम्यवेगित अभियधापद दृष्ट्वात्मा चण्डिका निधनेशया तमायन्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलिन वक्षसि सगतासु पपुर्दिव्या देवी शूलाग्रवीक्षत चालयन् सकलान् मृत्यु साधेदीपां च पर्वतं ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगतस्वास्थ्यमतिपाप निर्मलं च भवन्नव उत्पातमेघाशुलका जे प्रकाशस्ते समङ्गजु सरितमार्गयाहिन्नं तथा सश्चतपातिदे ततो देवगणा सर्वे हर्षनिभरसमानसा बाबुर्वर्णिहदे तस्मिन् गन्धर्वाललितं जगु अवाद्यंस्तथैवान्यं ननु तस्वास्परोगणा बभ्वपुण्यस्तथा वादा सुप्रभुभूदिवाकर जज्जुलुष्णाग्नय शान्तः शान्तदिग्जनितो स्वना। ॐ ध्यानम्। ॐ बालोरविद्युतमिन्दुकिरीटां त्वङ्गकुञ्जां नयनत्रयजुकुतां स्मेरमुखीं वरदाकुंसपाशाभीतिकरां प्रभजे भुवनेशीम्। ॐ ऋषिरुवाच देव्याहति तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्तां कात्यायनीं दृष्टवरिष्ठलाभा विकासि वक्ताब्ज विकासितासां देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर्ज गतोऽखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। आधारभूता जगतस्त्वमेका महीस्वरूपेण यतो स्थितासि अपांस्वरूप स्थितया त्वयितं दापियायुधे कृष्ण मलङ्गविर्यैम्। त्वं वैष्णवी सगति रनन्दविरिजा विश्वस्य बीजं परमासि माया सम्मोहितं देवी। समस्तमेत त्वं वै प्रसन्ना भुवि मुक्तिहेतुं विद्याः समस्ता स्तव देवि भेदा श्रिय समस्ता सकला जगत्सु तु एकया पूरितमम्बैतत् काति स्तुतिस्तव्य परापरोक्ति। सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनीं त्वं स्तुता स्तुत एकेव भवन्तो परमोगतय सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमस्तुतिं कलाकष्ठादिरूपेण परिणामप्रदायिनीं विश्वस्य परतो सगति नारायणि नमस्तुतिं सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्यत्रयम्बके गौरी नारायणि नमस्तुतिं सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमय्ये नारायणि नमस्तुतिं शरणागत दीनारद परित्राणपरायणिं सर्वस्यार्तिहरे देवी नारायणि नमस्तुतिं हंसजुगतविमानस्थे ब्रह्माणि रूपधारिणि कौसाम्यखरिके देवी नारायणि नमस्तुतिं त्रिशूलचन्द्राहीदरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमस्तुतिं मयूरकुक्कुटब्रूते महाशक्तिधरे नघे कौमारूपसंस्थाने नारायणि नमस्तुतिं शङ्खचक्रगदासङ्ग गृहीत परमायुधे प्रसिद्ध वैष्णवी रूपे नारायणि नमस्तुतिं गृहीतो ग्रहमाचक्रे द्रष्टं धृतवसुन्धरे वराहरूपिणी शिवे नारायणि नमस्तुतिं नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतद्यमे त्रैलोक्यत्राणसहिते नारायणि नमस्तुतिं किरीटिने महावज्रे सहस्रनयनज्ज्वलिं पुत्रप्राणहरे चेन्द्रे नारायणि नमस्तुतिं शिवद्युतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमस्तुतिं द्रष्टां कराळवदने शिरोमाला विभूषणे चामुण्डमुण्डमथने नारायणि नमस्तुतिं लक्ष्मी लज्ज महाविद्यै स्वद्धिपृष्ठि सुधद्रुवि महारात्रि महाविद्ये नारायणि नमस्तुतिं मेधे सरस्वती वरे भूतिबाभ्रवितामसि नियते त्वं प्रसीदेसि नारायणि नमस्तुतिं सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भायोऽस्त्राहीन देवी दुर्गदेवी नमस्तुतिं एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमस्तुतिं ज्वालाकरालमति उग्र मशेषासुरशोदनं त्रिशूलं पातु न भीते भद्रकाली नमस्तुतिं हीनस्थिततेजांसि सुनेना पूज्यजाजग सा घण्टा पातु न देवी पाप्यभ्यो न सुतानिवम् असुरासृगवसा पङ्गं चर्चिस्तस्ते करज्ज्वलं शुभाय खड्गो भवतु चण्डिके त्वां नता वयम्। रोगानुशेषा नपहंसि तुष्टा रुष्टा तु कामं सकलानभीष्टं त्वमाश्रितानां न विपन्नराणां त्वमाश्रिताय श्रयतां प्रयन्ति एतत् कृतं यत् कदनं त्वयाद्य धर्मदिशां देवी महासुराणां रूपेणैकै बहुधारतमूर्तिं कृत्वाम्बिके ततो प्रकृतिकन्या विद्यासु शास्त्रेषु विवेकदीपिं स्वाद्येषु वाक्येषु चकातुदन्या ममत्वतगर्तेति महान्धकारे बिभ्रामयत्ते तदतीप विश्वं रक्षियांसि यत्रो ग्रविशाश्च नागा यत्रार्यदस्यु बलानि यत्र दावानलो यत्र तथादिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकधा रयसिति विश्वं विश्वेश वन्द्या भवति भवन्ति विश्वाश्रयाये त्वयि भकति नम्रहां देवी प्रसीद परिपालयनोरिभीति नित्यं यथासुर वदतधुनैव सद्य पापानि सर्वजगतं प्रशमनयासु उत्पातपाकजनितं च महोपसर्गान् प्रणतानां प्रसीदोतं देवी विश्वार्तिहारिणी त्रैलोक्य वासिनामिडे लोकानां वरदा भव। देव्युवाच वरदाहं सुरगणा वरजं जन्मशेषदा तं वृणुध्वं प्रयच्छामि जगतामुपकारकम्। देवाऊचुः सर्वबाधा प्रशमन्नं त्रैलोक्य साखिलेश्वरी एवमेव त्वया कार्य मस्मदवैरिविनाशनम्। देव्युवाच वैवस्वते अन्तरे प्राप्ते अष्टाविंशतमे युगे शम्भनि शम्भस्य वन्या वसुस्पेतमहासुरं नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनीं पुनरप्यतिरुद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचितांस्तु दानवान् भैखन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरं रकदा दन्दा भविष्यन्ति दाढिमी कुसुमोपमां त्वतमां देवताः स्वर्गै मर्त्यलोके च मानवाः स्तुवन्तबाहुरिसन्धि सततं रक्तदन्दिगां भूयस्य शतवार्षिक्यां मनभृष्ट्यामनभञ्जि मुनिभिः सस्तुता भूमौ सम्भविष्याम्यजोनिजां ततः सतेन नेत्राणं निरीक्षिष्यामि जन्मनिं किरीटैः सन्ति मनुजः शताक्षिमिति मां ततः। ततो होमखिलं लोकमात्मदेह समद्भवै भरिष्यामि सुरासागे रार्वृष्टे प्राणधारकीं शाकम्बरीति विख्यातिं तदा ज्यास्याम्यहं भवे तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति। पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षयांसि भक्षयिष्यामि मुनीनां त्राणकारणां तदा मां मुनय सर्वै त्वस्यन्त्या नर्ममूर्तयं भीमादेवीति विख्यातं तन्मे नाम भविष्यति। यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्यषट्पदं त्रैलोक्यसहितार्थाय वधिष्यामि महासुरं भ्रामरिति च मां लोकास्तदा स्वस्यन्ति सर्वदम्। इत्थं यदा यदा बाधा दानवोथा भविष्यति तदा तदावतीर्याहं करिष्यामि संख्यम्। ॐ ध्यानम्। विद्युदामसमप्रभां मृगपति स्कन्धस्थितां भीषणां कन्याभीकरबालखेजविलस धस्थाभिरासीवितां हस्ते चक्रगदाशिखेटविशिखां शापङ्गुणं तर्जनीं बिभ्राणमनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्युवाच ऐभिस्तवै समां नित्यं स्वस्य यदा समाहितो तस्याहं सकलां बाधां नाशयिष्याम्य संशयं मधुकैटवनासञ्ज महिषासुरघातनं किरीटैः सञ्जयदवधं शम्भो निशुम्भयो अष्टम्यां चं चतुर्दश्यां नवम्यां चैकचेतस स्वसञ्जि चैव ये भगत्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चि दुष्कृतोत्थानचापद भविष्यति न दारिद्र्यं न चैवष्ठवियोजनं शत्रुतो न भयं तस्य दस्सितो वानराजत न शस्त्राणलतो घात कदापि सम्भविष्यति। तस्मान्ममेतमाहात्म्यं पठितव्यं समाहिति श्रोतव्यं च सदा भगत्या परं स्वस्ति हनिङ्गतम् उपसर्गनसंसास्तु महामारी समुद्भवं तथा त्रिविधमुत्पातं महात्म्यं समेन मम यत्रे तत् पठ्यति सम्यक् नित्यमायतने मम सदा न विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजाया अग्निकार्ये महोत्सवे सर्वं ममेतचरित मुचार्यं साव्यमेव च जानता जानता वापि बलिपूजां तथा कृतं प्रतिशिष्याम्यं वृत्तिया वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यानममेतमाहात्म्यं श्रुत्वा भगवती समन्वित सर्वबाधा विनिर्मुक्तौ धनधान्यसुतानितः मनुष्यमतप्रसादेन भविष्यति न संशयम्। श्रुत्वा ममेतमाहात्म्यं तथा तत्पतयो सभा पराक्रमं च युद्धेषु जायते निर्भयो पुमान् रिपव सङ्खयं नन्दी कल्याणं च भवद्यति नन्दति च कुलं वंशं महात्मं मम शृणुतं शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु जग्रासु महात्म्यं शृणुयान् मम उपसर्गः श्रमं जन्ति ग्रहपीडाश्च दारुणा दुःस्वप्नं च नुभिदृष्टं सुस्वप्नमुपजायति बालग्रहाभिभूतानां बलानां सन्धिकारकं सङ्गतभेदचङ्नृणां मैत्रीकरणमुत्तमं दुर्भूतानामशेषाणां बलहानिकरं वरं रक्ष्य भूतपिशाचानां पठनादिवनाशनं सर्वं ममेतमाहात्म्यं मम सन्निधिकारकं पशु पुष्प अर्घ्यधूपैश्च गन्धदीपैस्तथोत्तमेः विप्राणां भोजनर्होमै प्रोक्षणैर्यनियसम् अन्यस्य विविधैर्भोगी प्रदानैर्वसरणीवजां प्रीतिम्य क्रियते सास्मिन् सुकृतसुचरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतव्यो जन्मनां कीर्तनं मम युद्धे सुचरितं जनमे दृष्टदैत्यनिबर्हणम्। ॐ तस्मिन् युद्धवैरिकृतं भयं पुंसं न जायते जुस्माभिस्तुतो यो याश्च यार्षवर्मं श्रीविकृतां ब्राह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभाङ्मतिम् अरण्यप्रान्तरे वापि दवाग्निपरिवारित दस्युभिर्वापुतशून्यै गृहीत वापि शत्रुभिः सिंहव्याघ्रनुवातो वा वने वा वनहस्तिभिः राज्ञं क्रुधेन चाज्ञप्तु बाध्यबन्धगतोऽपि वा आघुन्नितवातीनं स्थितपोते महार्णवि पतश्च चापि शस्त्रेषु सङ्ग्रामे सधारणिं सर्वबाधासु घोरासु वेदनाभ्युदितोऽपि वा स्मरणममितचरितं नरमुच्यत सङ्कटा मम प्रभासिंहाध्या दस्युवैरिणस्तदा दुरादेव पलायन्ति स्मरतश्चरितं मम। ऋषिरुवाच इति कृत्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामिव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरन्तङ्गा स्वाधिकारं यथा पुरा यज्ञभागभुजे सर्वे चक्रभिर्निहतार्यो दैत्याश्च दिव्यानि यदि संविदेवारिपूजधि जगद्विध्वंसिने तस्मिन् महाकृतुबिडविक्रमे निशुम्भे च महावीर्यै शशा पातालमाजजु एवं भगवती देवी सान्निध्यापि पुनः पुनः शम्भुव कुरुते भूप जगतः परिपालनं त्वयितनमहि त्वयि विश्वं सैव विश्वं प्रसीयुते सायितादि विज्ञानं सृष्टारुद्धिं प्रयच्छति। व्याप्तं तयित सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव सृष्टिभवत्यजां स्थितिं करोति भूतानां सैव काले सनातनी भवकारुणां सैव लक्ष्मीवृद्धिप्रदाग्भिः सैव भावे तथा लक्ष्मी विनाशायुपजायतिं स्तुता सम्पूजिता पुष्पैः धूपगन्धादिभिस्तदा ददाति वित्तं पुत्राश्च मतिं धर्मै गतिं शुभाम्। ॐ ध्यानम्। ॐ बालार्कमण्डलाभासां चतुर्बाहुत्रिलोचनां पाशाङ्कुशवरार्भिति धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच एतत्ते कथितं भूप देवी महात्म्यमुत्तमम् एवं प्रभवसा देवी जयदं धार्यति जं विद्या तथैव क्रियते भगवत विष्णुमायां त्वया तमेष वैश्यैश्च तथैवान्यविवेकिनं मोह्यन्तमोहिताश्चैव मोहमेष्यन्ति चापरि तामुपै महाराज शरणं परमेश्वरीम् आराधिता शैव नूनां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वच श्रुत्वा सुरथ सनराधिप प्रणिपत्य महाभागं तं नृसिंहसंश्रितव्रतं निविर्णति ममत्तेनं राज्यापहरणेन च जगाम सद्यस्तपसि स च वैश्य महामुनि सन्दर्शनार्थमम्बाया नदीपुलिन संस्थित स च वैश्वस्तपस्देवीं देवी सुगतं वरं जपं तौ तस्मिन् पुलिने दिव्या कृत्वा मूर्तिं महिमम् अहर्णं च कृतो तस्या पुष्पधूपाग्नितर्पणिं निराहारु यथाहारु तन्मनस्कौ समाहितुं ददतुस्तबलिं चैव निजगात्रा सुगृहीतम् एवं समाराधियु स्त्री बिभर्षि तथात्मनो परितुष्टा जगधात्री प्रत्यक्षं प्राचण्डिका दिव्यी उवाच। इति तस्य वच श्रुत्वा सुरथ सनराधिप प्रणिपत्य महाभागं तं नृसिंहसंश्रितव्रतं निविर्णति ममत्तेनं राज्यापहरणेन च जगाम सद्यस्तपसि स च वैश्य महामुनि सन्दर्शनार्थमम्बाया नदीपुलिन संस्थित स च वैश्वस्तपस्देवीं देवी सुगतं वरं जपं तौ तस्मिन् पुलिने दिव्या कृत्वा मूर्तिं महिमम् अहर्णं च कृतो तस्या पुष्पधूपाग्नितर्पणिं निराहारु यथाहारु तन्मनस्कौ समाहितुं ददतुस्तबलिं चैव निजगात्रा सुगृहीतम् एवं समाराधियु स्त्री बिभर्षि तथात्मनो परितुष्टा जगधात्री प्रत्यक्षं प्राचण्डिका दिव्यी उवाच। यत् प्रार्थयेत त्वया भूप त्वया च कुलनन्दन मतस्तत् प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेयोवाच। ततो बभृनुपराज्यमभिर्भियंस्य जन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् स्वपि वैश्वस्ततो ज्ञानं बभ्रे निविर्नमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम्। दिव्योवाच। षडोपेरहोर्भिनृपते सोङ्राज्यं प्रापस्यते भवान् हर्त्वारि पुनःस्खलितं तव तत्र भविष्यति मृतस्य भूय सम्प्राप्य जन्म देवा विवस्वतः सावर्णिको नाम मनु भवान्न भूय भविष्यति वैश्यवर्जतया यस्य वरस्मतभिवाञ्छितः तं प्रयच्छामि ससिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेयोवाच। इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूर्वन्दहिता सद्यो भक्त्यताभ्यामभीष्टुता एवं दिव्यवरं लब्ध्वा सुरथा क्षतियरसव सूर्या जन्म समासाद्य शावर्निर्भविता मनोः एवं दिव्यवरं लब्ध्वा सुरथा क्षतियरसव सूर्या जन्म समासाद्य शावर्निर्भविता मनोः एवं दिव्यवरं लब्ध्वा सुरथा क्षतियरसव सूर्या जन्म समासाद्य सावर्निर्भविता मनोः। ॐ क्लीं ॐ तत्सत् ॐ क्लीं ॐ तत्सत् ॐ क्लीं ॐ तत्सत्। श्रीमार्कण्डेय पुराणे सावर्णिकमनन्तरे देवी महात्म्यं शारदीयो पूजा उत्सवकाले श्री श्री जय दुर्गाई सप्तशती उपाख्यानं सुरोथवस्वरप्रदान नाम त्रयोदश महात्म्यं चण्डीपठनम्। ॐ। ध्यानम्। बन्धुकगञ्जननिभं रुचिराक्षमाणां पाशाङ्कुशौ च वरदां निजबाहुदण्डै बिभ्राणमिन्दुसकला। भरणं त्रिनेत्र मरधाम्बिकी समनिशं वपुरास्तयामि। ॐ राजोवाचः विचित्रमिदमाख्यातं भगवन् भवता मम दिव्याश्रित्रमाहात्म्यं रगतबीजपधाश्रितं दैवश्रितमिहं शक्तुं रगतबीजै निपातिति चकार शम्भो यत्कर्म निःशुम्भस्याति कोपनम्। ऋषिरुवाच चकारकोपमतुलं रगतबीजै निपातिति शम्भासुरनिशम्भस्य हतस्वनसि चाहवे हन्यमानमहासैन्यं विलोक्यामर्षदूहन् अव्यधावनि सम्भोत मुख्ययासुरसेनया तस्याग्रतस्तथा पृष्टि पारसयस्य महासुरा छन्दष्टोष्टपुडा क्रुद्धा हन्दं देवीमुपाजयौ आजगाम महावीर्य शम्भोऽपि सोबलीप्रद निहन्दं चण्डिकां कोपा ऋतुवाजुद्धं तमात्रभि ततुजुद्धमतीवासि देवीया शम्भो निशम्मयो शरवर्षमतीवोग्रं मेघयरिव वर्षतं चेच्छदास्तास्रङ्गभ्यं चण्डिकासुरगतरै ताडयामास चङ्गीषु शस्त्रघैरीश्वरीश्वर निशुम्भं निशितं खड्गं चर्म चदाय सुप्रभम् अतायणमूर्धिं सिंहं देवीया वाहनमुत्तमं तडिते वाहने देवी शिरोप्रेणासिमुत्तमं निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् छिन्न चर्मणि खड्गे च शक्तिं चिक्षपसोऽसुर तामपश्यति धाचक्री चक्रिणाभिमुखागतं कोपाद्मातु निशुम्भोत शूलं जग्राहदानवः आयन्दं मुष्टिपादीनं देवी तच्चाप्यचूर्णयन् आविध्वदगदं सोऽपि चिक्षप चण्डिकां प्रति सापि दिव्या त्रिशूलेन भिन्न भस्मतमागता ततः परशुहस्तं तमायन्दं दद्यपुङ्गवम् आह्यत्य देवी बाणौ घैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भाददिवसङ्क्रुद्ध प्रजौहन्दो ममाम्बिकाम्। सरथस्तथातिउचै गृहीता परमायुधि भुजैरष्टभिरतूलै व्याप्यशेषं बभूनवं तमायन्दं समालोक्य देवी शङ्खमवादय जासद्धं च विधनुष्य करातीवतुसहं पुरयामास ककू निजघण्टासुनेन च समस्तदैत्यसंज्ञानं तेजबद्धो विधायिना ततसिंहमहानादि स्त्यादिदेव महामदे पुरयामास गगनं गां तथैव दिशो दश ततः काली समतपतिया गगनं क्षम्यताडयत् कराभ्यं तनिनादेन प्राक्स्त्वनस्ते तिरोहिता अट्टट्टः समशिवं शिवदेवती चकारः तैः शब्दैरसुरास्त्रीषु शम्भकोपं वरं यजौ दुरात्मं तिष्ठतिष्ठेति व्याजहारं विकाददा तदा जैत्यभीतं देवीरकाशसंस्थिति शम्भिना व्यक्तदा शक्ति मुक्त्वदलादिभीषणा आयन्दिवन्निकुटाभा सा निरस्तमहुलकया सिंहनादेन संवत्स्य व्याप्तं लोकत्रयान्तरं निर्घातनिस्वनघोर जितवानवनेपते शम्भमुखतं झरं देवी सम्भस्तं प्रयिताचरं चिच्छेद ससुरैरुग्री शतशोथ सहस्रश ततसा चण्डिका क्रुद्धा शूलेनाभिजगानतं सदधाभियुतो होमौ मूर्छितो निपपातः। ततो निसंभवे सम्प्राव्य चेतनामातकार्मुक आजघान शरीर्देवीं कालीं च शरणं तथा पुनश्च कृत्वा बाहूना मयुतं धनुजेश्वर चक्रायुधेन दितिज छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छदतनि चक्राणि सस्रे सायं कश्चदान् ततो निसंभवेगेन गदामादाय चण्डिकाम् अभियधावदवैहन्दं दत्यसेना समावृत तस्यापतदेवासु गदां चिच्छद चण्डिका खड्गेन सितधारेण स च शूलं समादधिं शूलहस्तं समायन्दं निसंभवमरार्दनं हृदिबिभ्यादशूलेन विगाविद्धेन चण्डिका भीनस्य तस्य शूलेन हृदयानि स्फुतोपर महाबलो महावीर्यै तिष्ठति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रास्य सुनवत्तद शिरसि खड्गेन ततो सा पदद्भुवि ततो सिंहदघादग्रो दष्टाक्षिणो शिरोधराम् असुरास्तं तथा काली शिवदेवति तथा परान्। कौमारी शक्तिर्भिर्न केचिन्नेषु महासुरा ब्रह्मणि मन्त्रोपतेन त्वेनान्य निराकृताः माहेश्वरीति शूलिन भिन्ना पितुस्तथा परि वाराहि तुण्डघातेन केचिचुन्निमृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यदानवः कृता वज्रेण चन्द्रहस्ताग्र विमुक्तेन तथा परिं केचिद्दिनेसुरसुरा केचिनष्टमहाहवा भक्षिताश्च परे काली शिवद्युति मृगाधिपै। ॐ ध्यानम्। हेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुसरयुताङ्कुश आसशूलं रम्यैर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरि हृदि भजामि धृतेन्दुलेखा। ॐ ऋषिरुवाच। निशुम्भं नियतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं दैव शम्भक्रुद्धिव्रवीव च बलाबलीपादृष्टितं मा दुर्गे गर्भमावह अन्यासं बलमाश्रित्य युध्यसे जातिमानिनी। देवी उवाच। एके बाहं जगत्रय्य द्वितीया काममापरा पश्येता दुष्टमज्जीव विसन्त्यो मतिभूतय ततः समस्ताथा दिव्यो ब्रह्माणि प्रमुखालयं तस्या दिव्यास्तनौ जग्मु रेके वासी तदाम्बिका। देवी उवाच। अहं विभूत्याः बौर्विरीहरूपे यदा स्थिता तत्सहुकं मयि केव तिष्ठाम्यजो स्थिरो भवः। ऋषिरुवाच। ततः प्रभृते युद्धं दिव्यसंभस्य चोभय पश्यतां सर्वदेवानामसुराणां च दारुणं सर्वशैषितैस्तस्त्रैस्तथा शैश्चैव दारुणी तयोर्युद्धमभूद्वयो सर्वलोकभयङ्करम्। दिव्यान्नस्त्राणि सदसो मुमुचेदान्यथम्बिका बभञ्चदानि दैत्येन्द्र शतपतिघातकरतभिः मुक्तानि तनचास्त्राणि दिव्यानि परमेश्वरी बभञ्चलेवोग्रु हुङ्कारोचरणादिभिः तथा सरस्वतीर्देवी माच्छादयत सोऽसुर सापि तत्कुपिता देवी धनुष्यच्छदते स्वि छिन्नधनुषि दैत्येन्द्र तथा शक्तिमथा दधि चिच्छेदविचक्रेण तामपश्य करीस्थितां तदा खड्गमपादाय शतचण्डं च भानव अभियधावत तदा देवीं दतीयानामाधिपीश्वर तस्यापतदेवासु खड्गं चिच्छद चण्डिका धनुर्मुग्धैषितिर्वाणी शर्मचर्ककरामलं हतास्वो तथा द्वितीय छिन्नधन्वपि सारथि जग्रहमुद्गरं घोर अम्बिका निधनोद्यद चिच्छदापतत तस्य मुद्गरं निशितैः तथा विशुध्यधावतं मुष्टिमध्यं विवेकवां समुष्टिं पातयमास हृदये दत्यपुङ्गव दिव्यास्तं चापि सा देवी तलेन रस्यतार्यं तलप्रहाराभियुतो निपपातमहीतले स दैत्यराज सहसा पुनरेव तथोत्थित उत्पत्य च प्रैघ्रुच देवीं गगनमास्थित तत्रापि सा निराधारा जुजुद्धे तन चण्डिका। निजुद्धखेदतादतीय चण्डिका च परस्परं चक्रतु प्रथमं सिद्ध्य मुनिविस्मयकारकं ततो निजुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षिप धरणीतले स क्षिप्तो धरणिं प्राप्य मुष्टिमध्यम्य वेगित अभियधावत दृष्ट्वात्मा चण्डिका निधनेशया तमायन्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलिन वक्षसि सगतासु पपुर्दिव्या देवी शूलाग्रवीक्षत चालयन् सकलान् मृत्यु साधेदीपां च पर्वतं ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगतस्वास्थ्यमतिवाप निर्मलं च भवन्नव उत्पातमेघाशुलका जे प्रकाशस्ते समङ्गजु सरितुमार्गयाहिन्नं तथा सश्चतपातिते। ततो देवगणा सर्वे हर्षनिभरसमानसा बाबुर्वह्निहदे तस्मिन् गन्धर्वाललितं जगो अवाद्यंस्तथैवान्यं ननुतस्वास्परोगणा बभ्वपुण्यस्तथा वादा सुप्रभुभूदिवाकर जज्जुष्णाग्नय शान्तः शान्तदिग्जनितो स्वना। ॐ ध्यानम्। ॐ बालोरविद्युतमिन्दुकिरीटां त्वङ्गपञ्चाङ्नयनत्रयजुकुतां स्मेरमुखीं वरदाकुंसपाशाभीतिकरां प्रभजे भुवनेशीम्। ॐ ऋषिरुवाच देव्याहति तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्तां कात्यायनीं दृष्टवरिष्ठलाभा विकासि वक्ताब्ज विकासितासां देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर्ज गतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरि देवी चराचरस्य। आधारभूता जगतस्त्वमेका महीस्वरूपेण यतो स्थितासि अपांस्वरूप स्थितया त्वयितं दापियायुधे कृष्ण मलङ्गविरिजैम्। त्वं वैष्णवी सगति रनन्दविरिजा विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेत त्वं वै प्रसन्ना भुवि मुक्तिहेतुं विद्याः समस्ता स्तव देवी भेदा श्रिय समस्ता सकला जगत्सु तु एकया पूरितमम्बयेतत् काति स्तुतिस्तब्ज परापरुक्ति। सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनीं त्वं स्तुता स्तुत एकेव भवन्तो परमोगतय सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमस्तुतिं कलाकष्ठादिरूपेण परिणामप्रदायिनीं विश्वस्य परतो सगति नारायणि नमस्तुतिं सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्यत्रयम्बके गौरी नारायणि नमस्तुतिं सृष्टिस्थितिविनाशानं शक्तिभूते सनातनि गुणाश्रये गुणमय्ये नारायणि नमस्तुतिं शरणागतदीनारद परित्राणपरायणिं सर्वस्यार्तिहरे देवी नारायणि नमस्तुतिं हंसजुगतविमानस्थे ब्रह्माणि रूपधारिणि कौसाम्यखरिके देवी नारायणि नमस्तुतिं त्रिशूलचन्द्राहीदरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमस्तुतिं मयूरकुक्कुटभ्रूते महाशक्तिधरे नघे कौमारूपसंस्थाने नारायणि नमस्तुतिं शङ्खचक्रगदासङ्ग गृहीत परमायुधे प्रसिद्ध वैष्णवी रूपे नारायणि नमस्तुतिं गृहीतो ग्रहमाचक्रे द्रष्टं धृतवसुन्धरे वराहरूपिणी शिवे नारायणि नमस्तुतिं नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतद्यमे त्रैलोक्यत्राणसहिते नारायणि नमस्तुतिं किरीटिनि महावज्रे सहस्रनयनज्जुलिं पुत्रप्राणहरे चेन्द्रे नारायणि नमस्तुतिं शिवद्युतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमस्तुतिं द्रष्टां कराळवदने शिरोमाला विभूषणे चामुण्डमुण्डमथने नारायणि नमस्तुतिं लक्ष्मी लज्ज महाविद्यै स्वद्धिपृष्टि सुधद्रुवि महारात्रि महाविद्ये नारायणि नमस्तुतिं मेधे सरस्वती वरे भूतिबाभ्रवितामसि नियते त्वं प्रसीदेसि नारायणि नमस्तुतिं सर्वस्वरूपे सर्वेशे सर्वसगति समन्विते भायोऽस्त्राहीन देवी दुर्गदेवी नमस्तुतिं एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमस्तुतिं ज्वाला। महाकराळमति उग्र मशेषासुरशोदनं त्रिशूलं पातु नभिते भद्रकाली नमस्तुतिं। हीनस्थिततेजांसि सुनिना पूज्यजाजग सा घण्टा पातु न देवी पाप्यभ्यो न सुतानिवम्। असुरासृगवसा पङ्गं चर्चिस्तस्ते करज्ज्वलं शुभाय खड्गो भवतु चण्डिके त्वां नता वयम्। रोगानुशेषा नपहंसि तुष्टा रुष्टा तु कामं सकलानभीष्टं त्वमाश्रितानां न विपन्नराणां त्वमाश्रिताय श्रयतां प्रयन्ति। एतत् कृतं यत् कदनं त्वयाद्य धर्मदिशां देवी महासुराणां रूपैनैकै बौधारतमूर्तिं कृत्वाम्बिके ततो प्रकृति कन्या विद्यासु शास्त्रेषु विवेकदीपिं स्वाद्येषु वाक्येषु चकातुदन्या ममत्वतगर्तेति महान्धकारे बिभ्रामयत्ते तदतीव विश्वं। रक्षियांसि यत्रो ग्रविशाश्च नागा यत्रार्यदस्यु बलानि यत्र दावानलो यत्र तथादिमध्ये तत्र स्थिता त्वं परिपासि विश्वं। विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकधा रयसिति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाश्रयाये त्वयि भकति नम्रः। देवी प्रसीद परिपालयनोरिभीति नित्यं यथासुर वदतधुनैव सद्य पापानि सर्वजगतं प्रशमनयासु उत्पातपाकजनितं स महोपसर्गान्। प्रणतानां प्रसीदोतं देवी विश्वार्तिहारिणी त्रैलोक्य वासिनामिडे लोकानां वरदा भव। देव्युवाच वरदाहं सुरगणा वरजं जन्मशेषदा तं वृणुध्वं प्रयच्छामि जगतामुपकारकम्। देवाऊचुः सर्वबाधा प्रशमनं त्रैलोक्य साखिलेश्वरी एवमेव त्वया कार्य मस्मदवैरिविनाशनं। देव्युवाच वैवस्वते अन्तरे प्राप्ते अष्टाविंशतमे युगे सोम्बनि सोम्बस्य वन्या वसुस्वेत महासुरं नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनीं पुनरप्यतिरुद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचितां स्तुतानवान् भैखन्त्याश्च तानुग्रां वैप्रचित्तान महासुरं रकता दन्ता भविष्यन्ति दाढिमी कुसुमोपमां त्वतमां देवताः स्वर्गै मर्त्यलोके च मानवाः स्तुवन्तबाहुरिसन्धि सततं रक्तदन्दिगां भूयस्य शतवार्षिक्यां मनभृष्ट्या मनभंसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्यजोनिजां ततः सतेन नेत्राणं निरीक्षिष्यामि जन्मनिं किरीटैः सन्ति मनुजः शताक्षिमिति मां ततः। ततो होमखिलं लोकमात्मदेह समद्भवै भरिष्यामि सुरासागे रार्वृष्टे प्रणधारकीं शाकम्बरिति विख्यातिं तदा जास्यामिहं भवे तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति। पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षियांसि वक्षयिष्यामि मुनीनां तृणकारणां तदा मां मुनय सर्वै स्वस्यन्त्या नर्ममूर्तयं भीमादेवीति विख्यातं तन्मे नाम भविष्यति। यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्यषट्पदं त्रैलोक्यसहितार्थाय वधिष्यामि महासुरं भ्रामरिति च मां लोकास्तदा स्वस्यन्ति सर्वदम्। इत्थं यदा यदा बाधा दानवोथा भविष्यति तदा तदावतीर्याहं करिष्यामरि सङ्ख्यम्। ॐ ध्यानम्। विद्युदामसमप्रभां मृगपति स्क। स्कन्धस्थितां भीषणां कन्याभीकरबालखेजविलस धस्थाभिरासेवितां हस्ते चक्रगदाशिखेटविशिखां शापङ्गुणं तर्जनीं बिभ्राणमनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्युवाच। ऐभिस्तवै समाग्नित्यं स्वस्य यद समाहित तस्याहं सकलां बाधां नाशयिष्याम्य संशयं मधुकैटवनासञ्ज महिषासुरघातनं किरीटैः सञ्जयदवधं शम्भो निशुम्भयो अष्टम्यां चतुर्दश्यां नवम्यां चैकचेतस स्वस्यञ्जि चैव ये भगत्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चि दुष्कृतोत्थानचापद भविष्यति न दारिद्र्यं न चैवष्ठवियोजनं शत्रुतो न भयं तस्य दस्सितो वा न राजत न शस्त्राणलतो घात कदाति सम्भविष्यति। तत्समानममितमाहात्म्यं पठितव्यं समाहिति श्रोतव्यं च सदा भगत्या परं स्वस्ति हनिङ्गतम् उपसर्गनसंसास्तु महामारी समुद्भवं तथा त्रिविधमुत्पातं महात्म्यं समेन मम यत्रे तत् पठ्यति सम्यक् नित्यमायतने मम सदा न विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजाया अग्निकार्ये महोत्सवे सर्वं ममेतचरित मुचार्यं साव्यमेव च जनता जनता वापि बलिपूजां तथा कृतं प्रतिशिष्याम्यं वृत्तिया वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यानममेतमाहात्म्यं श्रुत्वा भगति समन्वित सर्वबाधा विनिर्मुग्धौ धनधान्यसुतानितः मनुष्यमतप्रसादेन भविष्यति न संशयम्। श्रुत्वा ममेतमाहात्म्यं तथा तत्पतयोः वा पराक्रमं च युद्धेषु जायते निर्भयो पुमान् रिपवसङ्खयं नन्दी कल्याणं च भवद्यति नन्दति च कुलं वंशं महात्मं मम शृणुतं शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु जग्रासु महात्म्यं शृणुयान् मम उपसर्गः श्रमं यन्ति ग्रहपीडाश्च दारुणा दुःस्वप्नं च नुभिदृष्टं सुस्वप्नमुपजायति बालग्रहाभिभूतानां बालानां सन्धिकारकं सङ्गातभेदचङ्गृणां मैत्रीकरणमुत्तमं दुर्भूतानामशेषाणां बलहानिकरं वरं रक्ष्य भूतपिशाचानां पठनादिवनाशनं सर्वं ममेतमाहात्म्यं मम सन्निधिकारकं पशु पुष्प अर्घ्यधूपैश्च गन्धदीपैस्तथोत्तमेः विप्राणां भोजनर्होमै प्रक्षुणैर्यनियसम् अन्यस्य विविधैर्भोगी प्रदानैर्वसरणीवजां प्रीतिम्य क्रियते सास्मिन् सुकृतसुचरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतव्यो जन्मनां कीर्तनं मम युद्धे सुचरितं जनमे दृष्टदैत्यनिबर्हणम्। ॐ तस्मिन् युद्धवैरिकृतं भयं पुंसं न जायते जुस्माभिस्तुतो यो याश्च यार्षवर्मं श्रीविकृतां ब्राह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभाङ्मतिम् अरण्यप्रान्तरे वापि दवाग्निपरिवारित दस्युभिर्वापुत शून्यं गृहीत वापि शत्रुभिः सिंहव्याघ्रवातो वा वने वा वनहस्तिभिः राज्ञं क्रुधेन चाज्ञप्तु बाध्यबन्धगतोऽपि वा आघुन्नितवातीनं स्थितपोते महार्णवे पतश्च चापि शस्त्रेषु सङ्ग्रामेव सधारणिं सर्वबाधासु घोरासु वेदनाभ्युदितोऽपि वा स्मरणममितचरितं नरमुच्यत सङ्कटा मम प्रभासिंहाध्या दस्युवैरिणस्तदा दुरादेव पलायन्ति स्मरतश्चरितं मम। ऋषिरुवाच। इति कृत्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामिव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरन्तङ्गा स्वाधिकारं यथा पुरा यज्ञभागभुज सर्वे चक्रभिर्निहतार्यो दैत्याश्च दिव्यानि यदि संविदेवारिभोजधि जगद्विध्वंसिनि तस्मिन् महाकृतुविडविक्रमे निशुम्भे च महावीर्यै शशा पातालमाजजु एवं भगवती देवी सान्निध्यापि पुनः पुनः शम्भुव कुरुते भूप जगतः परिपालनं त्वयितनमहि त्वयि विश्वं सैव विश्वं प्रसीयुते सायितादि विज्ञानं सृष्टारुद्धिं प्रयच्छति। व्याप्तं तैत सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाली महामारी स्वरूपया शैव काले महामारी शैव सृष्टि भवत्यजां स्थितिं करोति भूतानां शैव काले सनातनी भवकारुणां शैव लक्ष्मीवृद्धिप्रदाग्भि शैव भावे तथा लक्ष्मी विनाशायुपजायते स्तुता सम्पूजिता पुष्पै धूपगन्धादिभिस्तदा ददाति वित्तं पुत्राश्च मतिं धर्मै गतिं शुभाम्। ओ।